वंशवृद्धिकरं दुर्गाकवचम्। शनैश्चर उवाच। भगवन् देवदेवेश कृपया त्वं जगत्प्रभो वंशाख्यं कवचं ब्रूहि मह्यं शिष्याय ते नख। यस्य प्रभावाद्देवेश वंशो वृद्धिर्हि जायते। सूर्य उवाच। शृणु पुत्र प्रवक्ष्यामि वंशाख्यं कवचं शुभम्। सन्तानवृद्धिर्यत्पाठाद् गर्भरक्षा सदा नृणाम्। वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्युता। मृतवत्सा स पुत्रा स्यात् स्रवद्गर्भा स्थिरप्रजा। अपुष्पा पुष्पिणी यस्य धारणाच्च सुखप्रसूः। कन्या प्रजा पुत्रिणी स्यादेतत् स्तोत्रप्रभावतः। भूतप्रेतादिजा बाधा या बाधा कलिदोषजा। ग्रहबाधा देवबाधा बाधा शत्रुकृता च या। भस्मीभवन्ति सर्वास्ताः कवचस्य प्रभावतः। सर्वे रोगाः विनश्यन्ति सर्वे बालग्रहाश्च ये। अथ कवचम्। पूर्वे रक्षतु वाराही चाग्नेयामम्बिका स्वयम्। दक्षिणे चण्डिका रक्षेत् नैऋत्यां शववाहिनी। वाराही पश्चिमे रक्षेद्वायव्यां च महेश्वरी। उत्तरे वैष्णवी रक्षेत् ऐशान्यां सिंहवाहिनी। ऊर्ध्वं तु शारदा रक्षेदधो रक्षतु पार्वती। शाकम्भरी शिरो रक्षेन्मुखं रक्षतु भैरवी। कण्ठं रक्षतु चामुण्डा हृदयं रक्षताच्छिवा। ईशानी च भुजौ रक्षेत् कुक्षिन्नाभिं च कालिका। अपर्णाह्युदरं रक्षेत् कटिं बस्तिं शिवप्रिया। ऊरू रक्षतु कौमारी जया जानुद्वयं तथा। गुल्फौ पादौ सदा रक्षेत् ब्रह्माणि परमेश्वरी। सर्वाङ्गानि सदा रक्षेत् दुर्गा दुर्गार्तिनाशिनी। नमो देव्यै महादेव्यै दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। मूलमन्त्रः। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्त्यै दुर्गायै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी सन्तानसौख्यं देहि देहि वन्ध्यत्वं मृतवत्सत्वं च हर हर गर्भरक्षां कुरु कुरु सकलबाधां कुलजां बाह्यजां कृताम् अकृतां च नाशय नाशय। सर्वगात्राणि रक्ष रक्ष गर्भं पोषय पोषय। सर्वोपद्रवं शोषय शोषय स्वाहा। फलश्रुतिः। अनेन कवचेनाङ्गं सप्तवाराभिमन्त्रितं ऋतुस्नानजलं पीत्वा भवेद्गर्भवती ध्रुवम्। गर्भपातभये पीत्वा दृढगर्भा प्रजायते। अनेन कवचेनाथमार्जितायानिषागमे सर्वबाधा विनिर्मुक्ता गर्भिणी स्यान्न संशयः। अनेन कवचेनेह ग्रन्थितं रक्तदोरकम्। कटिदेशे धारयन्ती सुपुत्रसुखभागिनी। असूतपुत्रमिन्द्राणां जयन्तं यत्प्रभावतः। गुरूपदिष्टं वंशाख्यं कवचं तदितं सदा। गुह्याद्गुह्यतरं चेदन्न प्रकाश्यं हि सर्वतः। धारणात् पठनादस्य वंशच्छेदो न जायते। इति श्रीवंशवृद्धिकरं दुर्गाकवचम्।